हा, इदानीम् आगच्छति खलु? न, सैलेण्ट् एव अस्ति। अस्तु। मम ज्येष्ठानां चरणेषु प्रणतयः सुहृत् कार्यकर्तृबन्धुभ्यः नमो नमः। अद्य एकां कथां प्राप्य भवतां पुरतः किञ्चित् वक्तुम् उपस्थितः अस्मि। वयं सामाजिकाः सर्वेपि पुत्राः, भारतमातुः पुत्राः, पितुः पुत्राः, परमपितुः पुत्राश्च। अतः मातरं प्रति, पितरं प्रति, परम पितरं प्रति च अर्थात् परमात्मानं प्रति अस्माकं कर्तव्यानि बहूनि सन्ति। इयं कथा तानि कर्तव्यानि एव स्मारयति। कथा अतिप्राचीना, चिरनवीना च। साहित्ये बहुवारं प्रसङ्गो अयम् अस्याः कथायाः अस्माभिः श्रुतः स्यात्। अद्य तं प्रसङ्गं सम्पूर्णं वयं कथामाध्यमेन अवगमिष्यामः। कथा अस्ति कठोपनिषदः। कथायाः आरम्भः यथा अस्माकं संस्कृतिः अस्ति, कार्यस्य आरम्भे, मध्ये, अन्ते च मङ्गलमाचरणीयम्। अतः कठोपनिषदि अपि कथायाः आरम्भे शान्तिपाठः कृतः। ॐ तदेव शान्तिपाठमहं वदामि। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। बहु प्रसिद्धः अयं मन्त्रः। सङ्गमन्त्रः, सङ्गठनमन्त्रः, भोजनमन्त्रः, एवं बहुधा अस्य प्रयोगः उपयोगश्च भवति। वस्तुतः मन्त्रोऽयं आचार्य-गुरु, आचार्य-शिष्यसम्बन्धम् आख्याति। गुरुः प्रार्थयति ईश्वरं, हे ईश्वर, आवयोः द्वयोरपि अर्थात् मम शिष्यस्य च सह एव रक्षां करोतु।
द्वयोः सह एव पालनं करोतु, अर्थात केवलं मम पालनं न, मम शिष्यस्य अपि, मम शिष्यस्य एव न ममापि। सह वीर्यं करवावहै, द्वयोः अपि पुरुषार्थः सह एव स्यात्। तत्र परस्परं कलहः द्वेषभावः इत्यादिकं न स्यात्। आवयोः अध्ययनमपि तेजस्वी भवतु, आवयोः परस्परं कलहः द्वेषः न स्यात्। अतः वयं यदा सङ्गे उपविशामः तदा मन्त्रम् इमं स्मरामः, सहैव भोजनं यदा कुर्मः तदापि इमं मन्त्रं वयं स्मरामः। अन्ते तापत्रयस्य शान्तिः, शान्ति शान्ति इति त्रिवारम् उक्त्वा उपनिषदि तापत्रयस्य अपि शान्तिः कृता। बहु प्रसिद्धः ऋषिः वाजस्रवा, तस्य च पुत्रः उद्दालकः, सरल स्वभावः, परम तपस्वी। सः स्वजीवने एकं यज्ञमाचरति। विश्वजित् नामकं यज्ञं करोति। तस्मिन् यज्ञे अतिथीनां, ब्राह्मणानां, याचकानां सर्वेषामपि सादरं कृत्वा सर्वेभ्यः अपि यत्किमपि अभीष्टं तेषां तत्सर्वमपि सः प्रयच्छति। कामनापूर्तये विश्वं जेतुम् आरम्भे सः स्वकीयान् दुर्गुणान् त्यक्त्वा इन्द्रियाणि वशीकृत्य अनन्तरं यज्ञमाचरति। यदा यज्ञस्य निर्विघ्नसमाप्तिः भवति तदा दक्षिणायाः कालः समायाति। ये ऋत्विजः यज्ञकार्यं सम्पादितवन्तः तेभ्यः दक्षिणा तु दातव्या। तस्य च कालस्य यत् प्रधानं धनमासीत् तदासीत् गोधनम्। इदानीं धनापेक्षया तद्धनम् अमूल्यधनमासीत्। अर्थात यदि तस्य समीपे गौ अस्ति स सुखेन जीवितुं शक्नोति। इदानीं धनम् अस्ति, तेन सह जीवनम् इच्छति, किन्तु तदर्थम् अन्नम् आवश्यकम्, अन्यान्यपि अन्य भोज्यपदार्थाः अपेक्षिताः जीवनं जीवितुं। गृहं विना जीवितुं शक्नोति मानवः, वस्त्रं विना अपि जीवितुं शक्नोति, किन्तु अन्नं विना, भोजनं विना तु न जीवति। गावः सर्वं प्रयच्छन्ति, अतः गावः विश्वस्य मातरः इति गवां विषये उक्तिः, सूक्तिः श्रूयते। अतः दुग्धेन भोजनं सर्वमपि लभ्यते। अतः तद्धनं विशेषधनम्, अमूल्यधनम् इति उक्तम्। यज्ञकर्मणि ये प्रधानाः ऋत्विजः आसन्, होता, अध्वर्यु, ब्रह्मा, उद्गाता, तेभ्यः प्रभूताः गावः दत्ताः। अन्ये ये ऋत्विजः आसन् तेभ्यः तत्प्रमाणेन किञ्चित् न्यूनं
अच्छा वाक् नेष्टा आग्निघ्र प्रतिहर्ता तेभ्यः किंचित न्यूनम, गावस्तुता नेता होता सुब्रह्मण्य तेषां कृते इतोपि किंचित प्रमाणेन न्यूनम। एवं दक्षिणा गोदान परंपरा तदा आसीत्। सः गोदान कार्यं सम्पादयन् आसीत्। गावः दक्षिणार्थं दातुं ऋत्विभ्यः नीयमानाः आसन्। तदा सः उद्दालकस्य पुत्रः नचिकेता तद् कार्यं पश्यति। दृष्ट्वा सः दुःखितः भवति। तस्य मनसि अकस्मात् श्रद्धा उत्पन्ना भवति। एते गावः निरन्द्रियाः सन्ति, अर्थात गर्भधारणे असक्ताः सन्ति। अग्रे जलं पातुम् आयुः एव न अवशिष्टं, तथा वार्धक्यमस्ति। दुग्धं सर्वमपि दुग्धमस्ति। अतः पिता एतान् गाः किमर्थं ददाति? उत्तमाः गाः मह्यं रक्षति, मतपुत्राय उपयोगिनः भविष्यन्ति इति मत्वा अनुपयोगिनः प्रयच्छति। एतत् नोचितम्। एतेन कार्येण तु अयं मम पिता आनन्दानामकं लोकं प्राप्स्यति, यत्र सुखमेव नास्ति, यत् तस्मिन् लोके दुःखमेव दुःखम् अस्ति। अतः एतादृशं भव्यं विशालं यज्ञम् आचर्यापि यदि मम पित्रा एतादृशः लोकः प्राप्तः, तर्हि एतादृशस्य यज्ञस्य किं फलम्? सः नचिकेता पुत्रः जानाति स्म यत् दानं पात्रे करणीयं, दानार्थं पात्रता अपेक्षिता। यः ददाति तत्रापि, यद् वस्तु ददाति तत्रापि पात्रता अपेक्षिता। यस्मै ददाति तत्रापि पात्रता अपेक्षिता। अतः बुभुक्षितेभ्यः भोजनं दीयते चेत् तद् पात्रत्वम्, उपयोगी वस्तु दीयते चेत् पात्रत्वम्। अतः सः चिन्तयति, किं तया क्रियते धेन्वा या न सूतेन दुग्धदा। सूक्ति अपि इयं नीति वचनेषु प्रसिद्धा। कोऽर्थपुत्रेण जातेन यो न विद्वान् न भक्तिमान्। अर्थात गावः सन्ति किंतु न सूते, गौ न सूते, न प्रसवं करोति, न दुग्धं ददाति। पुत्रः अस्ति, विद्वान् नास्ति, भक्तिमान् अपि नास्ति। अतः द्वयस्य अपि जीवनं निरर्थकम्, पुत्रस्य अपि गौरपि। अतः निरर्थकं गौ अयं मम पिता ऋत्विग्भ्यः ददाति। अतः मम पितुः इदानीम् अनिष्टात् रक्षा मया कर्तव्या।
एषः नचिकेता इतोपि ततोपि अधिकं चिन्तयति यत् मम पिता यज्ञेऽस्मिन् सघोषम् उक्तवान् यत् अहं यज्ञेऽस्मिन् सर्वस्वं ददामि। सर्वस्वं ददाति चेत् सर्वस्मिन् तु अहमपि अस्मि। यत्र पितुः स्वामित्वम् अस्ति तद्धने ममापि परिगणना अस्ति। गवां तु अस्ति एव। अतः सः नचिकेता पितरं वदति, भो पितः मह्यं कस्मै ददाति? पिता न किमपि वदति, प्रत्युत्तरं न प्रयच्छति। सः पुनरपि वदति, भो पिता मह्यं मां कस्मै ददाति? द्वितीयवारमपि पिता उत्तरं न ददाति। स तु बालः, यावत् उत्तरं न मिलति तावत् तस्य सन्तोषः नास्ति। अतः सः पुनरपि पृच्छति, भो पितः मां कस्मै प्रददाति? पितुः वारं वारं पृच्छावचनानि श्रुत्वा क्रोधः भवति। सः क्रोधेन वदति, अहं त्वां मृत्यवे ददामि। तद् वचनं स नचिकेता शृणोति। श्रुत्वा किञ्चित् दुःखितः भवति। अहं बहुषु प्रथमाचरणशीलः, बहुषु मध्यमः, किन्तु अहम् अन्त्यः तु नास्मि एव। अर्थात् आचरणशीलेषु पुत्रेषु यदा परिगणना भवति तदा मम प्रथमं स्थानं परिगण्यते। कुत्रचित् प्रसंगे, कार्यप्रसंगे मध्यमं परिगण्यते, किन्तु अधमं स्थानं तु कुत्रापि नास्ति। प्रथमं स्थानं नाम पितुः मनोरथं ज्ञात्वा एव कार्यसम्पादनम्, आज्ञापालनं, प्रथम आचरणशीलः। मध्यमं नाम पितुः आदेशं श्रुत्वा आज्ञापालनम्। एतद्द्वयं मम अस्ति, किन्तु पितुः वचनं श्रुत्वा आज्ञापालनं न। एतादृश दुर्गुणगणनायां मम कदाचिदपि गणना न भवति एव। अतः यदि मम पित्रा उक्तं अहं त्वां मृत्यवे ददामि, तर्हि मया तद्वचनं पालनीयम्। आज्ञापालनं मया कर्तव्यमेव। अतः सः नचिकेता वचनं पालयितुम् उद्युक्तः भवति। तदा सः पुनः एकवारं पित्रा सह चर्चां करोति। वदति पितरं, यत् हे पितः, अस्माकं पितॄणां ज्येष्ठानां च आचरणं पश्य। भवान् मम कृते गाः रक्षति। मनुष्यस्तु सस्यमिव अस्ति। सस्यम् उत्पद्यते, वर्धते, नश्यति। अतः अस्मादृशानां प्राणिनां जीवनमपि तथाविधमेव, शाश्वतं नास्ति।
अतः ये अस्माकं ज्येष्ठाः ऋषयः अस्माकं पूर्वजाः यथा आचरणं कृतवन्तः तथा अस्माभिः अर्थात् भवता आचरणं करणीयं। गोमोहः मास्तु। एवं बालावस्थायामेव सः पुत्रः पितरं बोधयति। अर्थात यदि पिता येन पितुः अपकीर्तिः भवति, निन्दा भवति, अन्यजनाः पितरम् उपहसन्ति, तादृशं कार्यं पुत्रः पश्यति चेत् तस्य प्रथमं दायित्वं पितुः तस्मात् रक्षाकरणं। कथञ्चिदपि ध्यात्वा अध्यात्वा कथमपि भवतु, किन्तु पित्रा कश्चन दोषः जातः तर्हि तस्य अनिष्टस्य निवारणं पुत्रस्य प्रथमं कर्तव्यम्। अतः सः पितरं बोधयति। बोधयित्वा पितुः वचनं पालयितुं सः यमस्य द्वारे तिष्ठति। यमस्तु बहिः गतः तत्र नास्ति, अतः यमी वदति भवान् तिष्ठतु, यदा यमः आगच्छति अहं भवान् उपस्थितः इति वदिष्यामि। 3 दिनानि व्यतीतानि, रात्रित्रयं व्यतीतम्, अनन्तरं यमः आगतः। यमस्य पत्नी आगते यमे सानुनयं वदति, हे सूर्यपुत्र, अग्नि एव ब्रह्मणातिथिरूपे गृहमागतः। अतः अर्घ्यपादादिभिः जलेन शान्तं करोतु। अर्थात यः अभ्यागतः अस्ति, अतिथिः अस्ति, तस्य विषये सा न अतिथि सामान्यः इति परिगण्य वदति, साक्षात् अग्निस्वरूपः एव। अग्निना सर्वमपि साध्यते। अग्निना यज्ञः भवति, यज्ञेन सर्वमपि सिद्ध्यति। अतः अयं साक्षात् ब्रह्मणातिथिः अग्निस्वरूपः एव अस्ति। वयं यदि अग्निदेवं प्रसन्नं कुर्मः तर्हि अस्माकं सर्वे मनोरथाः पूर्णाः भवन्ति। अतः अर्घ्यपादादिभिः उपायेन या अस्माकं संस्कृतिः अस्ति तेन परम्परया जलं प्रदाय तस्य आतिथ्यं करोतु। सा तदेव न तदपि वदति, यदि अतिथिः अनशनः अस्ति, अनशनः अतिथिः सर्वान् पुत्रपशून् विनाशयति एव। अतः अतिथिः अनशनः न भवेत्। अतः अर्घ्यपादादिकं कृत्वा तस्य भोजनस्य व्यवस्थामपि चिन्तनीया। यमः आदौ वदति तं बालं, अहं
बहिः आसम्, अतः आतिथ्यं भवतः आतिथ्य सत्कारम् अहं तथा न आचरितवान्, तस्य लाभं न प्राप्तवान्। किन्तु 3 दिनानि भवान् प्रतीक्षितवान् अस्ति, अतः अहं प्रसन्नः भूत्वा 3 वरान् तुभ्यं ददामि। वृणीष्व 3 वरान्। सः नचिकेता। कश्चन यदि सामान्यजनः भवेत् तर्हि धनादिकं स इच्छेत्, आत्मविषये किमपि इच्छेत्, किन्तु सः बालः पितृभक्तबालः आरम्भे यमं वदति, गौतमवंशीयः मम पिता उद्दालकः, तं प्रति सः उद्दालकः मां प्रति शान्तः भवेत्, प्रसन्नः भवेत्। यदा अहम् इतः गृहं प्रति गच्छेयं तदा सः प्रीतमनसा व्यवहरेत्। सः बालः गृहं प्रति अहं यदा गच्छेयम् इति वदति, अर्थात् तस्य मनसि सन्तोषः, अहं यमं प्राप्य अपि पितृसेवया पितृसमीपं गमिष्यामि इति तस्य आत्मसन्तोषः। पिता प्रसन्नः अस्ति चेत् सर्वलोकः अपि प्रसन्नः। अतः पुत्रस्य प्रथमं दायित्वं तदेव। पुत्रस्य कर्तव्यविषये नीतिग्रन्थापि तथैव वदन्ति, प्रीणाति यः सुचरितैः पितरं स पुत्रः, यत् भर्तुरेव हितमिच्छति तत् कलत्रम्। उत्तमकार्याणि कृत्वा यः पितरं प्रीणाति, प्रसन्नं करोति, सः एव तु पुत्रः। अतः मम पिता प्रसन्नः भवेत्, कोपं न कुर्यात्। अस्तु, सः यमः वदति, यदा भवान् गृहं प्राप्स्यति तदा मृत्युमुखात् भवन्तं निवृत्तं दृष्ट्वा सः पूर्ववत् प्रेम्णा व्यवहरिष्यति। पुत्राय अन्यत् किं, प्रथमः वरः प्राप्तः। अनन्तरम् अग्रे सः तत्रैव तुष्टः न भवति। पितरस्य प्रसन्नता तु अस्ति एव, तेन सह पुत्रस्य तदपि दायित्वं, स्वस्य उद्धारः, कुलस्य उद्धारः, सर्वेषां च कुलीयजनानाम् उद्धारः। अतः पुत्रः विद्वान् भवेत्, विद्वत्तया सह एव सः भक्तिमान् अपि भवेत्। अतः यस्य भक्तिः नास्ति तस्य जीवनं अल्पजीवनं, निरर्थकं जीवनं।
निरर्थकं नाम अस्मिन् संसारे सः पुनरपि जननं पुनरपि मरणं तेन क्रमेण गच्छति आगच्छति, एवमेव तस्य जीवनं प्रचलति। किन्तु भक्तिमान् अस्ति चेत् सः चिरसुखं प्राप्नोति, ईशकृपां प्राप्नोति, स्वर्गं प्राप्नोति, पुनरपि जननं मरणम् इत्यादिकं तस्य न भवति। अतः भक्ति अपि आवश्यकी। द्वितीयवरे सः नचिकेता वदति, एवं श्रुतम् अहं जानामि, स्वर्गे भयं नास्ति, तत्र वृद्धावस्था नास्ति, तृषा नास्ति, पिपासा नास्ति, दुःखं नास्ति, अमृतमेव अमृतम्। अतः अहं कथं स्वर्गप्राप्तिं कर्तुं शक्नोमि? स्वर्गप्राप्ति निमित्तं या अग्निविद्या अस्ति, ताम् अग्निविद्या नाम अग्निना यज्ञसम्पादनविद्यां भवान् बोधयति। यतो हि यज्ञेन सर्वं भवति। यमः वदति, अहं जानामि एतत् सर्वम् अत्यन्तं गोप्यमस्ति, गोपनीयमस्ति। तद् गोपनीयमपि अहं भवते कथयामि। प्रीतः अस्मि, अतः कथयामि। एवम् उक्त्वा तस्मै सः अग्नये कुण्डनिर्माणम् अर्थात् यज्ञवेदीनिर्माणम्, इष्टिकानां चयनं, मापनम् इत्यादिकं सर्वं बोधयति। अर्थात् कतिविधयज्ञाः कथं ते करणीयाः, तेषां विधानं किं, केन कस्य प्राप्तिः, किं फलम् इत्यादिकं सर्वमपि स गुह्यं बोधयति। अनन्तरं सः यद् मया बोधितं तत् सर्वम् अवगतं न वा, तद् ज्ञातुं सः परिपृच्छति। यद् मया बोधितं, यद् मया उक्तं तत् पुनरपि वद, किं मया किम् उक्तं। तदा सः नचिकेता सर्वमपि वदति। सः प्रसन्नः भवति। बालस्य विलक्षणबुद्धिम् अवलोक्य अतीव प्रसन्नः। इदमेव अग्निविज्ञानं श्रीमद्भगवद्गीतायां यदोक्तं, यज्ञात् भवति पर्जन्यः, पर्जन्यादन्नसम्भवः, अन्नात् भवन्ति भूतानि, यज्ञकर्मसमुद्भवः। अर्थात् अग्निना यज्ञसम्पादनं, तेन सर्वमपि लभ्यते। वृष्टिः भवति, अन्नं भवति, सर्वं भवति। अतः तद् अग्निविद्यां सः ज्ञातुम् इष्टवान् आसीत्। अतः अग्निविद्यां सः ज्ञातवान्। अनन्तरं सः यदा तृतीयवरम् इच्छति, तस्मात् पूर्वं सः
यमः तस्य विलक्षणबुद्धिं दृष्ट्वा इतोपि स्वपक्षतः एव वरं प्रयच्छति। नचिकेता, भवान् एकं वरं स्वेच्छया प्राप्नोतु, याचस्व अहं ददामि। अयाचिते सः वदति, भवान् विलक्षणबुद्धिः, अहम् अपरं वरं ददामि, अयम् अग्निः तव नाम्ना एव प्रसिद्धः भविष्यति इति वरमपि सः यमः तस्मै दत्तवान्। यदा तृतीयस्य वरस्य प्रसङ्गः आगच्छति तदा नचिकेता वदति, अयम् आत्मा किं? जनानां विचारः अस्ति, जनाः वदन्ति केचन अयं म्रियते, केचन वदन्ति न म्रियते। अतः एतस्य रहस्यं किम्? आत्मनः विषये भवान् बोधयतु। तदा यमः वदति, एषः अपि विषयः अतीव गुह्यविषयः, देवाः अपि बहुवारं पृष्टवन्तः, तेषामपि एतस्मिन् विषये विचिकित्सा आसीत्, अर्थात् सन्देहः आसीत्। अतः एषः विषयः भवतः न, अहं त्रीन् वरान् दत्तवान्, उक्तवान् भवतः ऋणी अस्मि, एकं वरं प्रत्यर्पय, एतद्विहाय अन्यं वरं किमपि याचस्व। नचिकेता बालः, बुद्धिकौशलं वचनकौशलं च प्रदर्शयति। भवादृशः वक्ता तु अलभ्यः, दुर्लभः। अयं वरः अपि अतुल्यः। अतः भवादृशं वक्तारं प्राप्य अहं क्षणम् इमं त्यक्तुं नेच्छामि। यमः तस्मै बहुविध लौभं दातुम् इच्छति। भवान् शतायुषः पुत्रपौत्रादीन् प्राप्नोतु, बहुपशून् प्राप्नोतु, हिरण्मय अश्वान् प्राप्नोतु, भूमिं वाद्ययन्त्रयुक्ताः स्वर्गवनिताः प्राप्नोतु, स्वर्गसुन्दर्यः प्राप्नोतु, किन्तु वरोऽयं मास्तु। नचिकेता, एतेषां सर्वेषामपि कः स्वभावः? तद् यमं वदति, भोगाः तु क्षणभङ्गुराः। अहं तु अनन्तकालम् इच्छामि, भवान् अत्यल्पकालं ददाति, शतवर्षाणि अल्पकालः। अहम् अमृतत्वं प्राप्तुम् इच्छामि, अतः अनन्तकालम् अहं जीवितुम् इच्छामि। मनुष्यः वित्तेन तर्पणीयः न। कश्चन तृप्तः भवति चेत् सा तृप्तिः न। तृप्तं धनं बहु प्राप्स्यामः। अतः एतत् सर्वं न इच्छामि। भवान् तु आत्मविषयं, परमात्मविषयं बोधयतु। तदा यमः परमात्मविषये वदति, ओम् इति अक्षरम् एतदेव सर्वम् अस्ति।
एतस्य आलम्बनमेव श्रेष्ठमस्ति, एतस्य उच्चारणमेव सर्वश्रेष्ठम्। आत्मनः विषये वदति न जायते म्रियते वा विपश्चित् नायं कुतश्चिन्न बभूव कश्चित् अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। सर्वम् आत्मनः परमात्मनः विषये च सः बहु विशदतया नचिकेतसं वदति। अनन्तरं सः तदपि वदति, कठोपनिषदः एव प्रथितं विश्वप्रथितं वाक्यम् उत्तिष्ठत जागृत प्राप्य वरान् निबोधत क्षुरस्य धारा निशिता दुरत्यया दुर्गम पथस्तत् कवयो वदन्ति। अर्थात हे पुत्र इदानीम् उत्तिष्ठ, जागृतिं प्राप्नोतु, वरान् प्राप्य निबोधत। वराः अर्थात ये अस्माकं श्रेष्ठाः जनाः सन्ति, मनीषयः सन्ति, ऋषयः सन्ति, तेषां समीपं गत्वा यद् ज्ञानमस्ति, आत्मविषयकं ज्ञानमस्ति, तद् ज्ञानं प्राप्नुहि। अयं मार्गः क्षुरस्य तीक्ष्णधारावत् मार्गः अस्ति। एवं कवयः वदन्ति, सुधियः एवं वदन्ति, चेष्टाः श्रेष्ठाः एवं वदन्ति। अतः मार्गस्य दुर्गमता विषये अपि यमः वदति, पुरुषार्थं कर्तुं यमः वदति, अनन्तरं निष्कामभावनया कर्माणि कुर्वन् मनुष्यः परं तत्त्वं विन्दति। अतः किं निष्कामकर्म, का भावना कर्मणि विधातव्या, कीदृशः पुरुषार्थः करणीयः, किं करणीयं किं न करणीयं, तत्सर्वमपि सः बोधयति। नचिकेता यत् चिन्तयति तत् कार्यं साधयति एव। सः पितुः प्रसन्नतां कारयति, उत्तमानि कार्याणि कृत्वा यमस्य प्रसन्नतां प्राप्नोति। संपूर्ण कुलस्येव तस्य कुलस्येव तारणाय अमृतत्वं ज्ञानं प्राप्नोति। क्षणं जीवितुं न इच्छति। इदानीं तस्य नचिकेतसः कार्याणि एतस्मिन् काले स्मरणीयानि सन्ति। न वित्तेन तर्पणीयः मनुष्यः, लोलुपत्वं, धनमेव सर्वस्वम् अस्ति, ज्ञानस्य का आवश्यकता, ज्ञानस्य तु मूल्यमेव नास्ति इति कथयितारः पुत्राः बहवः स्युः, मिलेयुः, किन्तु तेषां वचनानि न शाश्वतानि, न सत्यानि।
तृप्तिस्तु ज्ञानेन एव भवति। अतः ज्ञानप्राप्तिविषये, परमात्मज्ञानप्राप्तिविषये अस्माकं प्रयत्नः अपेक्षितः। जागृतिः अपेक्षिता, पुरुषार्थः अपेक्षितः। अस्माकं केनापि कार्येण दुःखं न स्यात्, तथा अस्माभिः आचरणीयम्। पितुः वचनानि पालनीयानि। अतः पुत्रविषये केवलं तद् न पर्याप्तं, पुन्नाम नरकात् त्रायते इति पुत्रः। केवलं संस्कारमात्रकर्ता अग्निदाहे शिरसि तस्य धनञ्जय वायोः क्रियां कर्तुमेव पुत्रः इति न। पुत्रस्तु कुलतारकः भवति। उत्तमकार्याणि उत्तमचरितैः यदा सः पितरं प्रीणाति, तदा न केवलं पिता एव प्रीणाति, अपि तु सम्पूर्णकुलमपि प्रीणाति। तस्य गन्धः सर्वत्रापि समाजे प्रसरति। अतः अनया कथया वयं नचिकेतसः प्रसङ्गं ध्यात्वा तस्य कार्याणि स्मृत्वा आचरेमश्चेत् अस्माकं जीवनस्य धन्यता स्यात्। अस्याः कथायाः प्रासङ्गिकता, उपयोगिता च कथामाध्यमेन मया निरूपिता। सर्वैरपि कथेयं श्रुता। सर्वेषामपि साधुवादः। धन्यवादः। नमो नमः।